नमो नमः। नमो नमः। गतकक्षायाम् अस्माभिः किं पठितम् आसीत् स्मरन्ति वा? ज्ञानसिन्धो आम्, भावना विषये अस्माभिः पठितः। किं पठितम् आसीत् भावना विषये? तत्र भावनायाः लक्षणं किम् अस्ति इति, एवं भावना कतिधा इति। अस्तु, अद्य ततः किञ्चित् अग्रे चलामः। गतदिवसे अस्माभिः भावनालक्षणं पठितम् आसीत्। इदानीं भावनायाः भेदद्वयम् इत्यपि अस्माभिः गतदिवसे पठितम् आसीत्। दृश्यते वा इदानीं पुरतः? आम्। भवितुर्भवनानुकूलो भावकव्यापारविशेषः भावना इति भावनायाः लक्षणम् अस्माभिः गतकक्षायां पठितम्। एषा भावना द्विधा वर्तते, शाब्दी भावना, आर्थी भावना इति भेदद्वयम्। तत्र का शाब्दी भावना इति जिज्ञासायाम् अस्माभिः पठितम् पुरुष प्रवृत्ति अनुकूल भावक व्यापार विशेषः शाब्दी भावना। आर्थी भावना का इति जिज्ञासायां स्वर्गेच्छा जनितो याग विषयो यः प्रयत्नः स आर्थी भावना उच्यते इति लक्षणं पठितम्। एवं भावनायाः विशेषतः शाब्द भावनायाः लक्षणसंगतिः अपि दृष्टा आसीत् अस्माभिः। इदानीं ततः परं वयं अग्रे चलामः। तर्हि शाब्दी भावना का इति यद् अस्माभिः पठितं यत् पुरुषस्य प्रवृत्ति अनुकूल भावकस्य भावयितुः जनस्य यः अभिप्राय विशेषः व्यापार विशेषः सः अभिप्राय विशेष एव शाब्दी भावना इति उच्यते। सा शाब्दी भावना प्रत्ययस्य लिङ्त्वांशेन उच्यते। पुस्तकस्य पङ्क्तिः एव अत्र पुरतः स्थापिता अस्ति। लिङ् श्रवणे यदा यजेत स्वर्गकामः अथवा एतत् त्यजतु, गतदिवसे उदाहरणं दत्तम् आसीत्। आचार्यः देवदत्तं कथयति गाम् आनय। एतद् वाक्यं श्रुत्वा देवदत्तः विशेषतः अस्मिन् वाक्ये यत् लिङ् अंशः अस्ति प्रत्यये, नाम आ उपसर्गपूर्वक नी धातु इत्यत्र आनय, किन्तु यदि लट् लकारः स्यात् तर्हि आनयति। देवदत्तः गाम् आनयति इति वाक्ये श्रुते देवदत्तस्य प्रवृत्तिः न भवति, किन्तु यदा देवदत्तः स्व आचार्य मुखात् देवदत्त गाम् आनय इति वाक्यं शृणोति, तदा तस्य श्रोतुः देवदत्तस्य प्रवृत्तिः भवति। किमर्थम्? आनय इत्यत्र लोट् लकारः अस्ति। अहं गतकक्षायाम् अपि उक्तवान् यत् लिङ्त्व अंशेन केवलं लिङ् लकारस्य एव ग्रहणं न कर्तव्यम्, अपि तु तेन सह लोट् लकारः अपि, तव्यत् प्रत्ययः, अनीयर् प्रत्ययः, एते सर्वेपि यत्र यत्र प्रवर्तकत्वं ज्ञायते तत् सर्वं ग्रहीतव्यम्, उपलक्षणम् अस्ति। तर्हि लिङ् श्रवणे यदा आनय इति देवदत्तः शृणोति तदा अयं मां प्रवर्तयति, एषः आचार्यः मां गवानयन कर्मणि प्रवर्तयति इत्युक्ते मत् प्रवृत्त्यनुकूल व्यापारवान् अयम्। तस्य आचार्यस्य वाक्यं श्रुत्वा देवदत्ते प्रवृत्तिः जायते। तत् कथं जायते? यदानीं देवदत्तः जानाति
तस्य लिङ्त्वांशस्य अर्थबोधः भवति। यद् एषः आचार्यः एवम् इच्छति, एतस्य आचार्यस्य एषः अभिप्रायः अस्ति यदहं गवानयनकर्मणि प्रवृत्तः स्याम् इति। इत्युक्ते मत् प्रवृत्ति अनुकूल व्यापारवान् अयम्। मम या प्रवृत्तिः अस्ति तस्याः प्रवृत्तेः अनुकूलः जनकः। व्यापारः कुत्र अस्ति? आचार्ये अस्ति। अत एव मत् प्रवृत्ति अनुकूल व्यापारवान् अयम् इति नियमेन प्रतीयमानत्वात्। अस्य अंशस्य नियमेन प्रतीतिः भवति। पुनश्च यच्च यस्मात् प्रतीयते नियमेन विशेषतः तत् तस्य वाच्यं भवति। यः अर्थः यस्मात् शब्दात् प्रतीयते सः अर्थः तेन शब्देन उच्यते, तस्य शब्दस्य वाच्यं भवति, अर्थं भवति, अर्थः भवति। यथा गो शब्दस्य गोत्वं वाच्यं। यदा यदा गो इति शब्दः उच्यते तदा तदा तत्र गोत्वम् इति अर्थस्य प्रतीतिः जायते। तर्हि मत् प्रवृत्ति अनुकूल व्यापारवान् अयम् इति अर्थ प्रतीतिः यदा भवति तेन एतद् ज्ञायते यत् प्रवृत्ति अनुकूल व्यापार विशेषः तस्मिन् आचार्ये वर्तते। यः शिष्यं देवदत्तं गामानय इति वाक्यम् उक्तवान्। अत एव अत्र टङ्कणे कश्चन प्रमादः। स च प्रवृत्ति अनुकूल व्यापार विशेषो लोके पुरुषनिष्ठो अभिप्राय विशेषः। लोके तु एषः अभिप्राय विशेषः कुत्र भवति? यः भावयिता पुरुषः अस्ति, यः भावकः पुरुषः अस्ति, यः प्रेरकः पुरुषः अस्ति, तस्मिन् प्रवर्तके पुरुषे, भावके पुरुषे, एषः प्रयोजके व्यक्तौ एषः अभिप्राय विशेषः भवति। किन्तु वेदः तु पुरुषस्य रचना नास्ति। अतः वेदे तु पुरुषाभावात् पुरुषस्य अभावः अस्ति। अतः वेदे एषः अभिप्राय विशेषः कुत्र तिष्ठति? तर्हि शास्त्रकारः कथयति लिङ्गादिशब्दनिष्ठ एव। किमर्थं? न हि वेदः पुरुषनिर्मितः। अत्र पश्यन्तु, मीमांसकाः वेदस्य अपौरुषेयत्वं कथयन्ति। मीमांसकानां दृष्ट्या वेदाः अपौरुषेयाः वर्तन्ते। अपौरुषेयः इत्युक्ते वेदः कस्यापि पुरुषविशेषस्य रचना नास्ति। केनापि वेदवाक्यानां प्रणयनं न कृतं, रचना न कृता। किमर्थमिति एषः उपक्रमः मीमांसकानां। पश्यन्तु, मीमांसकैः वेदानां स्वतः प्रामाण्यम् अङ्गीकृतम्। स्वतः प्रामाण्यं नाम यया सामग्र्या ज्ञानं जन्यते तया एव तस्य प्रामाण्यम् अपि निश्चीयते। इत्युक्ते परतः अन्यस्य कस्यचित् प्रमाणस्य अपेक्षा न भवति, तत् स्वतः एव प्रमाणम्। तर्हि वेदानां स्वतः प्रामाण्यम् अङ्गीकृतं। न केवलं वेदानां, सर्वस्यापि स्वतः एव प्रामाण्यं स्वीक्रियते प्रमाणजातस्य। वेदानां स्वतः प्रामाण्यं यदि रक्षणीयं तर्हि वेदानाम् अपौरुषेयत्वम् अपि साधनीयं भवति। किमर्थमिति यदि वेदाः पौरुषेयाः स्युः तर्हि पुरुषकृतप्रमादाः दोषाः तत्र भवितुम् अर्हन्ति। पुरुषेषु दोषाः भवितुम् अर्हन्ति एव। अतः पुरुषवाक्यानामपि प्रामाण्यं न स्यात् इति धिया वेदाः अपौरुषेयाः इति मीमांसकाः कथयन्ति। तर्हि अपौरुषेयत्वं कथं साध्यते वेदानाम्? अतः अत्र श्लोकवार्तिकस्य वार्तिकमिदं
मीमांसा न्यायप्रकाशकारः आपदेवः उदाहरति। वेदस्याध्ययनं सर्वं गुर्वध्यनपूर्वकं वेदाध्ययन सामान्यात् अधुना अध्ययनं यथा। वयं पश्यामः अस्माकं परिसरस्य वेदविभागे अपि यदा वेदस्य अध्ययनं भवति तदानीं वयं पश्यामः गुरुः वेदमन्त्रं पठति, तत् श्रुत्वा शिष्याः अनुपठन्ति, तमेव वेदमन्त्रं ते शिष्याः अनुपठन्ति। इत्युक्ते वेदस्य सर्वम् अध्ययनं, स्वाध्यायो अध्येतव्यः इति अध्ययनविधि प्रयुक्तम् अध्ययनं, स्वशाखाध्ययनं सर्वमपि गुरु अध्ययनपूर्वकं भवति। इत्युक्ते इदानीं सामान्यतया वयं पश्यामः, अधुना अपि तथैव अस्ति। एषः वेदं पठति इत्युक्ते कस्मात् पठति? स्वयं स्वमनसा पठति वा? न, गुरु अध्ययनपूर्वकम्। इत्युक्ते गुरुः वेदमन्त्रं वदति, हरिः ओं गणानां त्वा गणपति, एषः शिष्यः अपि तद् अनुवदति। सः गुरुः कथं पठितवान्? सः स्वस्मात् गुरोः पठितवान्, सः तस्यापि अध्ययनं गुरु अध्ययनपूर्वकम्। एवं कश्चन प्रथमतया कर्ता न स्मर्यते वेदस्य, येन वेदानां पौरुषेयं सिद्ध्येत। तर्हि एतेन वार्तिकेन वेदस्य अपौरुषेयत्वं कुमारिलभट्टपादेन साधितम्। इत्युक्ते वेदाः अपौरुषेयाः। यद्यपि यदा भवन्तः मीमांसासूत्रं पठिष्यन्ति, तत्र भाष्यं विशेषतः शाबरभाष्यं पठिष्यन्ति, तत्र एषः पक्षः महता उद्यमेन स्थापितः अस्ति। यतोहि तत्र पूर्वपक्षः इदं वाक्यं कथयति, यद् केन कठ इत्यादि समाख्याश्रवणात् वेदाः पौरुषेयाः इति भवति। तदानीम् आख्याप्रवचनात् इति सूत्रेण उच्यते यदा एतेषां शाखाविशेषाणाम् एवं समाख्या तस्य तस्य ऋषेः प्रवचनकारणात् अस्ति। सः तस्य विशिष्टशाखायाः अध्ययनं प्रवर्तितवान् इति कारणतः तन्नाम्ना शाखायाः व्यवहारः अस्ति, न तु सः तस्य मन्त्रस्य रचयिता अस्ति इति। अत एव परम्परायां ऋषयः मन्त्रदृष्टारः इति उच्यन्ते। ते मन्त्रान् दृष्टवन्तः, न तु रचितवन्तः। अतः वेदानाम् अपौरुषेयत्वं स्वीक्रियते। पुनश्च तत्र अर्थवादवाक्यानां कारणतः कदाचित् पूर्वपक्षस्य एवं शङ्का भवितुमर्हति यत् वेदेषु अनित्यपदार्थानां निरूपणमस्ति, वेदेषु इतिहासवचनानि सन्ति इति कारणतः वेदानाम् अपौरुषेयत्वं न सिद्ध्यति इति। तत्र सिद्धान्ती कथयति यत् एतानि अर्थवादवाक्यानि सन्ति। पुनः एषः कल्पः अपि अन्तिमः इति नास्ति, आदिमः इत्यपि नास्ति। किमर्थं? संसारः अनादिः अस्ति, जगन्नित्यत्वं मीमांसकैः स्वीक्रियते। यः कल्पः स कल्पपूर्वः इति न्यायेन संसारस्य अनादित्वात् ईश्वरस्य च सर्वज्ञत्वात्, ईश्वरः सर्वज्ञः अस्ति, तर्हि सः किं वेदस्य रचनां करोति वा? न। ईश्वरो गतकल्पीयं वेदम् अस्मिन् कल्पे स्मृत्वा उपदिशति। सः केवलम् उपदेशं करोति तावत्। एतद् वस्तुतः भाट्टमीमांसायाम् अनन्तरम् एतादृशानि वचनानि दृश्यन्ते। अन्यथा तु ईश्वरः स्मरणं कृत्वा उपदिशति इति अन्येषु ग्रन्थेषु तथा उल्लेखः नास्ति। वेदानाम् अपौरुषेयत्वम् अवश्यमस्ति। परवर्तिनि काले भाट्टमीमांसायाम् ईश्वरस्य अस्तित्वं स्वीकृतं प्रायः, किन्तु स्वीकृतेपि ईश्वरे सः वेदानां रचयिता अस्ति इति यथा न्यायदर्शने
उच्यते तथा मीमांसा दर्शने तथा न स्वीक्रियते। सः केवलं स्मरणं करोति, उपदिशति। एतावता एव उपपत्तौ, एतावता एव वेदस्य अपौरुषेयत्वं साधितं भवति। तर्हि किमर्थं प्रमाणान्तरेण अन्यदर्थम् उपलभ्य सः कश्चित् रचनां कृतवान् इति कल्पना कर्तव्या, न कर्तव्या इति भावः। रचितत्व कल्पना अनुपपत्तेश्च। एतेन वेदस्याध्ययनं सर्वं गुरुवध्ययनपूर्वकम् इति वार्तिकेणैव वेदापौरुषेयत्वं साधितं। यः कल्पः स कल्पपूर्वः। मीमांसा दर्शनं पूर्ण प्रलयं न स्वीकरोति। अतः सर्वोऽपि कल्पः कल्पपूर्वः भवति इति न्यायेन, कल्पः इत्युक्ते चतुर्णां युगानाम् एकः कल्पः भवति, कल्पान्ते प्रलयः भवति इति अन्ये पौराणिकाः स्वीकुर्वन्ति। मीमांसक पूर्णप्रलयं भवति इति स्वीकुर्वन्ति, किन्तु मीमांसकाः कथयन्ति एवं नास्ति। प्रत्येकमपि कल्पः कल्पपूर्वः भवति। तस्मात् पूर्वः अपि कश्चन कल्पः अस्ति, तदनन्तरमपि कल्पः अस्ति। अनेन ज्ञायते यत् संसारः अनादिः अस्ति। तर्हि इदानीं पश्यतु, ईश्वरस्य आवश्यकता सृष्टेः निमित्तकारणरूपेण नैयायिकाः स्वीकुर्वन्ति अथवा वेदान्तिनः यथा स्वीकुर्वन्ति तथा ईश्वरस्य कल्पनायाः आवश्यकता न भवति। यतोहि एतत् जगत् अनादि अस्ति। एतेन वेदापौरुषेयत्व साधनेन, जगन्नित्यत्व साधनेन किं साधितं? वेदानां स्वतः प्रामाण्यं साधितम्। अतः कश्चन पुरुषः वेदानां रचनां कृतवान् इति रचितत्वकल्पना अनुपपन्ना भवति। ततश्च एतत् किमर्थम् उच्यते? शाब्दिभावना इति वक्तव्या। पुरुषाभावात् सा शाब्दभावना शब्दनिष्ठा एव। वस्तुतः शब्दश्रवणानन्तरमेव अर्थबोधः जायते। अतः शाब्दी भावना इति उच्यते। अतः एव शाब्दी भावना इति व्यपदिशन्ति। सा च शाब्दी भावना अंशत्रयम् अपेक्षते। सा एव न, या कापि भावना भवति, शाब्दी भावना एव न, भावना सामान्यमेव। यतोहि पश्यन्तु, यजेत स्वर्गकामः इति वाक्येन भवन्तः पठितवन्तः, तत्र त प्रत्ययेन भावना उच्यते। त प्रत्ययस्य लिङ्त्व अंशेन शाब्दी भावना उच्यते, आख्यातत्व अंशेन आर्थी भावना उच्यते। किन्तु त प्रत्ययेन भावना एव उच्यते। उभाभ्यामपि अंशाभ्यां भावना एव उच्यते इति गतकक्षायां पठितं। तत्र एवकारेण अस्माभिः ज्ञातं, यदा मीमांसकाः प्रत्ययार्थ भावना विशेष्यक शाब्दबोधम् एव स्वीकुर्वन्ति। अतः या कापि भावना भवतु, सा अंशत्रयम् अपेक्षते एव। अंशत्रयं किं? भावयेत् इति यदा उच्यते, यजेत स्वर्गकामः इत्यस्य शाब्दबोधः किं? यागेन स्वर्गं भावयेत्। तत्र भावयेत् इति भावनायाः आकांक्षा त्रयम् अस्ति। किं भावयेत् इत्युक्ते साध्यं किम्? तर्हि उच्यते इष्टं भावयेत्, स्वर्गं भावयेत्। पश्यन्तु, सामान्यतः यजेत इत्यत्र यज इति प्रकृतिः धातुः, त इति प्रत्ययः। अत्र धात्वर्थः अस्ति यागः। त प्रत्ययेन भावना उच्यते। यदा भावनायाः साध्याकांक्षा भवति, इत्युक्ते किं भावयेत्, तदा यद्यपि समानपदोपात्तत्वात् यागस्य तत्र अन्वयः वक्तव्यः आसीत्, तथापि योग्यतायाः अभावात् भिन्नपदोपात्तस्य स्वर्गस्य ग्रहणं कृतं। स्वर्गं भावयेत्। किमर्थं? किं साधयितुं वयम् इच्छामः? सामान्यतः मानवः स्वर्गविशेषमेव भावयितुम् इच्छति। तदेव कश्चन जनः कामयते। स्वर्गः नाम सुखविशेषः। यन्न दुःखेन संभिन्नं न च ग्रस्तमनन्तरं
अभिलाषोपनीतं च तत् सुखं स्वः पदास्पदम्। तर्हि प्रत्येकं मानवः स्वर्गमेव भावयितुम् इच्छति इति कारणतः योग्यतावशात् भिन्नपदोपात्तस्य अपि स्वर्गस्य शाब्दभावनायाः साध्यत्वेन ग्रहणं कृतं। किं भावयेत्? स्वर्गं भावयेत्। केन भावयेत्? अत्र समानपदोपात्तस्य यागस्य ग्रहणं कर्तव्यं। धात्वर्थः यागः करणत्वेन अन्वयं प्राप्नोति। केन भावयेत्? यागेन भावयेत्। कथं भावयेत् इति कर्तव्यता। तत्र प्रयाजादि अंगजातसमूहेन भावयेत् इति आर्थिभावना विषये एतदस्ति। इत्युक्ते साध्यं किं साधनं किम् इति कर्तव्यता का। एतद् भावना सामान्यस्य विषये अहम् उक्तवान्। यदा शाब्दी भावना विषये उच्यते तदा शाब्दभावनायाः साध्यं किम्? शाब्दभावना का प्रवर्तना प्रेरणा स च अभिप्राय विशेषः भावक व्यापार विशेषः। भावकः कः? प्रेरकः पुरुषः। तस्य अभिप्राय विशेषः शाब्द भावना। तस्य साध्यं किम्? तस्य अभिप्राय विशेषः यः भावके पुरुषे तिष्ठति तस्य साध्यं किम् अस्ति? प्रवृत्तिः भवेत्। प्रवृत्ति नाम आर्थी भावना। अतएव शाब्द भावनायाः साध्यं गाम् आनय। अत्र गाम् आनय इति वाक्ये प्रत्ययांशेन उच्यमाना या शाब्दी भावना सा किं वाञ्छति? देवदत्ते प्रवृत्तिः भवेत्। प्रयत्नः भवेत् देवदत्तस्य। कुत्र? गवानयन कर्मणि देवदत्तस्य प्रयत्नः भवेत्। सः प्रयत्नविशेषः एव आर्थी भावना इति गतदिवसे अस्माभिः पठितम्। अतः शाब्द भावनायाः साध्यं किम्? आर्थी भावना एव साध्यत्वेन अन्वेति। तर्हि साध्यम् इति जिज्ञासायां साध्याकांक्षायां वक्ष्यमाणा अंशत्रयोपेता एषा आर्थी भावना या साध्यत्वेन उच्यते एतस्याः अपि अंशत्रयमस्ति। सापि किं भावयेत्, केन भावयेत्, कथं भावयेत् इति साध्याकांक्षां साधनाकांक्षाम् इति कर्तव्यताकांक्षां च धारयति। अतः शाब्दभावनायाः साध्यं किम्? तत्र पंक्तिं पश्यन्तु। साध्याकांक्षायां वक्ष्यमाणा अंशत्रयोपेता आर्थी भावना साध्यत्वेन संबध्यते। किमर्थम्? एक प्रत्ययगम्यत्वेन समानाभिधान श्रुतेः। एतद् उक्तं गतदिवसे उक्तं। यजेत इत्यत्र त प्रत्ययस्य लिङ्त्व अंशेन शाब्दभावना उच्यते, आख्यातत्व अंशेन आर्थी भावना उच्यते। तर्हि एकेन एव प्रत्ययेन शाब्दभावना अपि गम्यते, आर्थी भावना अपि गम्यते। तर्हि एक प्रत्यय गम्यत्वेन समानाभिधान श्रुते, समानम् अभिधानम् अस्ति द्वयोः। अतएव समानाभिधान श्रुति किं? ता प्रत्ययः। समानाभिधान श्रुति का ता प्रत्यय। तेन शाब्दी भावना अपि उच्यते, आर्थी भावना अपि उच्यते। अतः शाब्द भावनायाः साध्यम् आर्थी भावना भवति। एक प्रत्यय गम्यत्वेन समानाभिधान श्रुतेः। दूरं न गन्तव्यम्। अन्वयः द्रष्टव्यः चेत् समीपस्थे एव सम्बन्धं करोति। तर्हि साधनं किम्? अत्र ग्रन्थकारः एकं प्रश्नम् उपस्थापयति। का पंक्तिः अस्ति अग्रे? पुस्तकम् अस्ति पुरतः? आम् अस्ति महोदय। किम् अस्ति अग्रे? किं पठ्यते? यद्यपि संख्यादीनाम् अपि एक प्रत्यय गम्यत्वं समानं तथापि अयोग्यत्वात् न तेषां भाव्यत्वेन अन्वयः। उत्तमम्। ग्रन्थकारः अत्र प्रश्नम् उपस्थापयति। भवान् उक्तवान् खलु यदा एक प्रत्यय गम्यत्वेन समानाभिधान श्रुते यजेत इत्यत्र त प्रत्ययेन शाब्द भावना अपि उच्यते, आर्थी भावना अपि उच्यते। अतः एक प्रत्यय गम्यत्वम् अस्ति उभयोः। अतः
शाब्दी भावना साध्याकांक्षायाम् अंशत्रयोपेताम् आर्थी भावनाम् अंगीकरोति। तत्र साध्यकांक्षायाम् आर्थी भावनायाः अन्वयः क्रियते। तदेक प्रत्ययगम्यत्वेन समानाविधानश्रुते इति उक्तं। तर्हि एक प्रत्ययगम्यत्वं तु संख्यादीनाम् अपि अस्ति। त इति प्रत्ययेन संख्या अपि ज्ञायते। प्रत्ययेन संख्या उच्यते खलु। यथा गच्छति इति यदा उच्यते तदानीम् एकः गच्छति, गच्छतः इति उच्यते तर्हि अत्र कर्ताद्वयम् अस्ति। गच्छन्ति इति बहुवचनं यदा उच्यते बहवः कर्तारः सन्ति इति ज्ञायते। एवं गच्छेत् एकः, गच्छेतां, गच्छेयुः, एवं यजेत, यजेतां, यजेरन् इत्यादिषु संख्याबोधः अपि तु अस्ति। प्रत्यये धात्वर्थे तु संख्यायाः नास्ति आवश्यकता, किन्तु प्रत्ययेन संख्या अपि ज्ञायते। गच्छति, कः गच्छति? एकः कश्चित् बालकः वा देवदत्तः वा यज्ञदत्तः वा गच्छति। गच्छन्ति इति उच्यते चेत् प्रत्ययेन ज्ञायते संख्या। तर्हि संख्या अपि प्रत्ययगम्या अस्ति। तेन लिङ्त्वांशेन नाम प्रत्ययेन त इति प्रत्ययेन संख्या अपि ज्ञायते। तर्हि किमर्थं साध्यरूपेण शाब्दी भावनायाः साध्याकांक्षा यदा भवति तदा साध्यरूपेण संख्यां किमर्थं वयम् अन्वेतुं न शक्नुमः इति प्रश्नः पूर्वपक्षः उपस्थापयति। तत्समाधानम् अयोग्यत्वात् न तेषां भाव्यत्वेन अन्वयः। संख्यादीनाम् अयोग्यता अस्ति, योग्यता नास्ति। का योग्यता नास्ति? साध्यत्वेन अन्वेतुं योग्यता नास्ति। यथा इदानीम् अहं वदामि ज्ञानसिन्धो पञ्च आनयतु। यदि ज्ञानसिन्धु प्रश्नं करिष्यति न, पञ्च किम् आनेतव्यमस्ति भो, पञ्चचषकान् आनयामि अथवा पञ्चपुस्तकानि आनयामि, किमपि वदतु। पञ्च आनेतुं न शक्यते। संख्या साध्यत्वेन यः यत् किमपि साध्यमस्ति तस्य विशेषणत्वेन प्रयुक्ता भवितुम् अर्हति, किन्तु साक्षात् संख्यायाः साध्यत्वं वक्तुं न शक्यते। अतः अयोग्यता अस्ति, साध्यत्वेन अन्वयं प्राप्तुं योग्या नास्ति इति कारणतः संख्यादीनां यद्यपि एकप्रत्ययगम्यत्वं समानमस्ति तथापि योग्यतायाः अभावकारणतः भाव्यत्वरूपेण अन्वयः न भवति। अस्तु, करणाकांक्षायां लिंगादिज्ञानं करणत्वेन संबध्यते। तर्हि केन भावयेत् इति या जिज्ञासा भवति शाब्दभावनायाः, यदा साधनाकांक्षा भवति तदानीं लिंगादिज्ञानं करणत्वेन अन्वयं प्राप्नोति। किमर्थम् इति? तस्य च करणत्वं, लिंगादिज्ञानस्य यत् करणत्वम् अत्र उच्यमानमस्ति, एतत् करणत्वं न भावना उत्पादकत्वेन। अरे तस्य लिंगादिज्ञानं नास्ति श्रोतुः, तदापि अभिप्रायविशेषः तथैव अस्ति। भावकस्य अभिप्रायविशेषः तु अस्ति एव। तेन उक्तं गच्छेत्, एषः यः श्रोता अस्ति सः संस्कृतं न जानाति। गच्छेत् इति पदस्य अर्थबोधः नास्ति, लिङ्क्त्वा अंशस्य अर्थबोधः नास्ति, अतः तस्य प्रवृत्तिः अपि न भवति श्रोतुः। किन्तु श्रोतुः प्रवृत्तिः न भवति इति कारणतः किं प्रयोजकपुरुषे यः प्रेरकः पुरुषः अस्ति तस्मिन् किं सः अभिप्रायविशेषः नास्ति वा? अस्ति। अतः अत्र यत् करणम् उच्यते लिङ्गादिज्ञानं तद् भावना उत्पादकत्वेन न उच्यते। यथा सन्निकर्षस्यैव रूपादिज्ञाने, यथा रूपादिज्ञानं सन्निकर्षेण जायते तथा अत्र न वक्तुं शक्यते। किमर्थं? सन्निकर्षात् प्राक् रूपज्ञानस्यैव यथा सन्निकर्षेण किं भवति? रूपस्य ज्ञानम् उत्पद्यते। ज्ञानस्य रूपं न उत्पद्यते, रूपस्य ज्ञानम् उत्पद्यते। तथा लिंगादिज्ञानात् प्राक् शब्दधर्म भावनाया अभाव प्रसंगात्। यदि एवं स्वीकरिष्यन्ति,
यदा रूपादि ज्ञानं सन्निकर्षेण ज्ञायते तद्वदेव शाब्द भावना अपि लिंगादि ज्ञानेन उत्पद्यते इति स्वीक्रियते चेत् लिंगादि ज्ञानात् प्राक् शाब्द भावनायाः अभाव प्रसंगः भविष्यति। अतः एव उक्तम्। किंतु भावना भाव्य निर्वर्तकत्वेनैव भावनायाः भाव्यं किम्? आर्थी भावना प्रवृत्तिः। तस्याः प्रवृत्तेः प्रयत्नस्य निर्वर्तकत्वेन संपादकत्वेन लिंगादि ज्ञानं करणत्वेन संबध्यते। इत्युक्ते यदि लिंगादि ज्ञानम् अस्ति तर्हि आर्थी भावना इत्युक्ते प्रवृत्तिः भविष्यति, अन्यथा न भविष्यति। अतः साध्यभूता या प्रवृत्ति रूपा आर्थी भावना, प्रयत्न रूपा आर्थी भावना, तत्र संपादकत्वेन लिंगादि ज्ञानं करणरूपेण अन्वयं प्राप्नोति। यतोहि श्रोता यदा गच्छेत् अथवा गच्छतु अथवा गच्छ इति वाक्यं श्रुत्वा तस्य लिंगादि ज्ञानं भवति, तदानीमेव मत्प्रवृत्ति अनुकूल व्यापारवान् अयम् इति विज्ञाय सः प्रवृत्तः भवति। अतः लिंगादि ज्ञानं करणम्। इदानीं साध्यं ज्ञातम्, आर्थी भावना साध्यम् अस्ति, लिंगादि ज्ञानम् अस्ति, अतः प्रवृत्तिः भविष्यति इति साध्य साधन विवेकः जातः। इति कर्तव्यता कांक्षायाम्, इति कर्तव्यता इत्युक्ते कथं भावयेत्, कर्तव्यस्य प्रकारः इति कर्तव्यता, कथं करणीयं, कथं भावयेत्। इदानीम् अहं कमपि छात्रं वदामि, भवान् इतः अस्माकं परिसरात् बस स्थानकं गच्छतु। यदा गच्छतु इति तु इति लोट्लकारं श्रुत्वा तस्य ज्ञानं भवति, एषः शिक्षकः मां गमनकर्मणि प्रेरयति, इत्युक्ते मयि बसस्थानकगमनाय प्रवृत्तिः सञ्जायेत इति एषः इच्छति इति ज्ञात्वा एषः प्रवृत्तः भवति। तदा साधनस्य तस्य जिज्ञासा भवति, मया केन गन्तव्यं, तस्य आर्थी भावना अस्ति, तस्यापि जिज्ञासा अस्ति, आकांक्षात्रयम्। अत्र किं भावयेत्? बस स्थानकं भावयेत्। केन भावयेत् इत्युक्ते तत्र साधनं किं गमनस्य? द्विचक्रिका इति साधनत्वेन अन्वयं प्राप्नोति। किन्तु साधनम् अस्ति चेदपि साध्यं देवदत्तः द्विचक्रिकया विद्यालयं गच्छति। इदानीं पश्यतु, विद्यालयः अत्र गमनक्रियायाः साध्यभूतः। साधनं किं? द्विचक्रिका इति। अहम् एतद् सहज उदाहरणेन स्पष्टीकरोमि। द्विचक्रिका अपि अस्ति, विद्यालयः अपि अस्ति, किन्तु यावत् इति कर्तव्यता नास्ति। तत्र द्विचक्रिकायाः उपयोगः कथं करणीयः, तस्य कर्तव्यप्रकारस्य ज्ञानं नास्ति, तावत् साध्यस्य प्राप्तिः न भवति। अतः कथं भावयेत्, क्रिया का, कर्तव्यतायाः प्रकारः कः इति जिज्ञासा भवति। अतः सः कथं भावयेत् इति प्रश्नेन इति कर्तव्यता ज्ञायते। तर्हि इति कर्तव्यताकांक्षायां, शाब्दभावनायाः इति कर्तव्यताकांक्षायां प्राशस्त्यज्ञानम् इति कर्तव्यतात्वेन अन्वयं प्राप्नोति। किम् एतत् प्राशस्त्यज्ञानं? वायुर्वे क्षेपिष्ठा देवता इति अर्थवादवाक्यैः जन्यते प्राशस्त्यज्ञानम्। अस्मिन् विषये श्वः विस्तरेण चर्चां करिष्यामः। प्राशस्त्यज्ञानविषये, यतोहि अर्थवादस्य निरूपणं तत्र किञ्चित् कर्तव्यं भविष्यति। अस्तु, धन्यवादः।